श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीहयवदन कलाकलनमालिका सचित्रपूर्णेन्दुनिभं विचित्रं सतां वसन्तं हृदये महात्मम् अजादियज्ञेशम् अजायमानं मधुम्बजे विष्णुमहं हयास्यं विशाखयादीतविभूतियुग्मः सहर्ष बध्यात पदाब्जयुग्मः श्रुतो हि नाम्ना मधुसूदनो मां रमाधवो रक्षतु वाजिवक्त्रः। ज्येष्ठं वरिष्ठं मिथुनं मनोज्ञं त्रिविक्रमं सत्त्वगुणावदातं शुक्रस्य शुक्रं नयनापहन्तु ग्रीष्मापहं वाजिमुखं प्रपद्ये। आषाढनूत्राम्बुदभव्यदृश्यं यद्वा मनोभीष्टदमश्ववक्त्रं ग्रीष्मार्दितः कर्कटकानुकारी श्रयेषु चिच्क्षेत्रम् अतीव भोग्यं। श्रोणोद्भवं श्रीधरम् अच्छकान्ति प्रभुं नभो नायककोटितुल्यं सिंहास्यमाभाति यथैव तत्त्वं हयाननं भूरि कृपाभिवर्षी। नमस्यमेतज्जगतां नमस्यं भद्रस्य सङ्कल्पकम् आशुभद्रं यथैव कन्या वृणुतेनुरूपं भजे हृषीकेशमहं हयास्यं। यदाश्वयुक्षारदचन्द्रबिम्बं मनोज्ञम् अश्वास्यमिषे विशेषात् तुलाविहीनं मम पद्मनाभं सदा वदन् शर्म लभेय दिव्यं। हिंसारकं मृच्छिकरूपमध्वा श्रुतिप्रदीपो मधुमाजगान सकार्तिकेयादुनितस्स दोर्जो दामोदरो नः प्रददातु भद्रं। मृगाश्वशीर्षो वचसाम भूमिः धनुर्विना दुष्टविनाशकारी हेमाभम् अन्तः करणाभिरामं सहं भजे केशवम् आदिमूर्तिं। सहस्ययाश्लिष्टमिदं रहस्यं पुष्टं प्रकृष्टं मकरेण साकं नारायणं पुष्यतं हयास्यं व्याख्यानमुद्रामहितं प्रपद्ये। तपोमहीयः सुहमान् मुखोऽयं यन्माधवाराधनमध्यलब्धं कुम्भोऽम्बसा पूर्ण इवास्मि लोके माघं भजेयं हयशीर्षदैवात्। तपस्यतो मे सुचिरं हयास्यः गोविन्दरूपः शुभम् आतनेतु नीरोद्वतो मीन इवान्यथा स्यां यत्फुल्गुणायोत्तरमस्ति भद्रम्। अन्त्रयन् वायननिना धनिना हरिसेवया मणिना गुणिना सान्द्रा कलिता मणिमालिका इति श्रीहयवदन कलाकलनमालिका समाप्ता।